अत्र प्रथमसूत्रे अथ योगानुशासनमित्यस्य अधिरारार्थत्वं व्युत्पाद्य योगस्य च समाध्यर्थकत्वं व्युत्पाद्य अनुशासनात्मकः अर्थः तत्र मिश्रैः सम्पः। इदानीं तद्विवेचन यथा विज्ञानभिक्षुणा कृता तत्सूत्रस्य व्याख्यानम् इदानीम् आरभ्यते। यश्चिन्मात्ररतोऽपि नित्य विमलोपाधिर्गुणैरीश्वरः हेयैः क्लेशमुखैर्गुणैर्विरहितो मुक्तः सदा निर्गुणः सः एवं भूतः यः चेतनमात्रस्वरूपः। तत्र केचन धर्मादयः ज्ञानादयो वा धर्म केऽपि गुणाः तत्र न सन्ति। एवं केवलं चेतनस्वरूपः अत्र च नित्यविमलीकृतोपाधेर्गुणैः ईश्वरः जगन्नियन्त्रिकः जगद्विषिता परमेश्वरः नित्यविमलोपाधे या उपाधिः यस्य उपाधौ कश्चन मलः दोषादयो न सन्ति एवं भूतः सर्वेश्वरः हेयैः क्लेशगुणैः क्लेशमुखैर्गुणैर्विरहितो मुक्तः सदा निर्गुणः। अथ च बुद्धेर्ये गुणाः ये भावाः धर्माधर्म ज्ञानाज्ञान वैराग्यैश्वर्यादिभिः अथ च सत्त्वरजस्तमो गुणैः सर्वथा रहितः। यतो हि सत्त्वरजस्तमस्त्रिगुणात्मिका प्रकृतिः तत्परिणामभूताः दुःखादयः जायन्ते तेभ्यः रहितः परमेश्वरः। सः परमेश्वरः असमान् बुद्धिगुणैः स्वयं निगदितान् स्वांसान् कृपासागरः अंशान् चित्तभावस्तु अत्र पुरुषस्य बहुत्वात् ईश्वरस्य च विलक्षणत्वात् अंशत्वं तु तथैव प्रतिपादयितुं शक्यते। यथा ज्ञानादिराहित्यम् ईश्वरे अस्ति तथैव ज्ञानादिराहित्यम् अन्येष्वपि पुरुषेषु विद्यते। अतः औपचारिकः अंशांशित्वभावः जीवेश्वरयोः तथापि अंशत्वेन यो विचारः सः परमेश्वरः बुद्धिगुणैः स्वयं निगदितान् स्वयमेव पुरुषः बुद्धेः सत्त्वरजस्तमो समस्वरूपैः गुणैः बद्धान् असमान् कृपासागरः दीनान् मोचयितुः मोचय प्रभो गुणमयं पाशं दह लीलया स्वकीयया लीलया गुणमयं सत्त्वरजस्त्रिगुणात्मकं पाशं बन्धं दह विनाशयन् मोचयतु असमात् सांसारिकबन्धनात् मुक्तं करोति इति भावः। श्रीपातञ्जलभाष्य दुग्धजलधिर्विज्ञानरचनाकरो वेदव्यासमुनीन्द्र बुद्धि खनितो योगीन्द्रपेयामृतः पेयामृतः श्रीमद्वार्तिकमन्दरो भूदेवै रमृतं तदस्त्र भवतु विज्ञानविज्ञैरिह श्रीमद्वार्तिकमन्दरः गुरुतरः मन्थानदण्डोप्यते। यतो हि समुद्रमन्थने कश्चन मंथानदण्डः अपेक्षितो भवति एवं योगशास्त्ररूपजलधेः मंथनार्थं कश्चन दण्डः विज्ञानभिक्षुणा अर्प्यते। अवधिः कीदृशः पातञ्जलभाष्य दुःखजलधि श्रीपातञ्जलभाष्य दुग्ध जलधिर्विज्ञानरचनाकरः श्रीपातञ्जलभाष्य स्वरूपः यह दुग्ध जलधि अर्थात यस्य पारं नास्ति एवं भूतः अमृतमय
दुग्ध पदेन अत्र किम अमृत स्वरूप जस्य ज्ञानेन कस्यापि दुःखस्य प्राप्तिर भवितुम नार्हति अतएव असौ भाष्य दुग्ध जलधि अथ विज्ञान रूप विज्ञानात्मकानाम रतनानाम आकर खनि एवं वेद व्यासेन मुनीन्द्रेण च पतंजलि इत्यादिना कपिलाच पतंजलि करता रहा एवं भूतैः मुनीन्द्र बुद्धि खनिता वेद व्यास मुनीन्द्र बुद्धि खनिता योगीन्द्र पेयामृत यह योगीन्द्राणां योगी श्रेष्ठानां पेयम अमृतम जस्र विद्यते असौ ग्रंथः सूत्रभाष्यात्मकः भूदेवैः अमृतं तदत्र भवितुं कथितुं विज्ञान विज्ञैः जनैः मंथन कर्तारः विज्ञान वेत्तारः एवं भूतैः भूदेवैः अमृतम अमृतलाभार्थम श्रीमद्वार्तिक मंदरः गुरुतरः श्रेष्ठः अतिशयेन श्रेयान् गुरुः इति गुरुतरः एत मंथानदंडः मया अर्प्यते यतो हि समुद्र स्वरूपस्य योग भाष्यस्य योग शास्त्रस्य मंथनार्थम अर्थात योग शास्त्र प्रतिपादितानां अर्थानां उद्बोधनार्थम मया यह जो है मया योग वार्तिकम विरच्यते समर्प्यते सर्ववेदार्थसारोत्र वेदव्यासेन भाषिता योग भाष्य मिशेणातो मुमुक्षूणाम इदं गति इदं तावत् समस्तानां वेदानां ये अर्थाः प्रतिपाद्याः विषयाः तेषां सारभूतः असौ वेदव्यासेन भाषितः योग भाष्य व्याजेन मुमुक्षूणां गति मार्ग एषः मुमुक्षूणां मोक्ष साधनमिदम् अतः इदं वितन्यते गंगाद्याः सरितो यदवत् अभ्येदंसेषु संस्थिता सांख्यादि दर्शनान्येव दर्शनान्येवम् अस्यैवांशेषु कृत्स्नसः यथा समुद्रस्य अंगभूताः अंशभूताः गंगा यमुनाद्याः नद्यः भवन्ति तथैव अस्य योगशास्त्रस्य अंशभूताः सांख्यादयः ये सांख्यादीनि शास्त्राणि विद्यन्ते अतः सांख्यैरभिधमेव प्रतिपाद्यते योगशास्त्रेणापि प्रतिपाद्यते अतः सांख्य दर्शन योग दर्शनयोः समानतन्त्रत्वमस्ति या पद्धति सांख्यानां विद्यते सैव पद्धति अत्रापि विद्यते परन्तु इदं योग दर्शनं सर्वथा स्वस्वरूप प्रतिपादकम् यतो हि स्वस्वरूपातिरिक्तं मुक्तावस्थायां यथा सांख्य प्रदर्शिता विवेक ख्याति पार्थक्य ज्ञान प्रकृति पुरुषयोः विवेक ज्ञान तत्तु न वास्तविकं स्वरूप ज्ञान वास्तविकं तु पुरुषस्य स्वरूपं चेतनमात्रं चैतन्यमात्रं विद्यते चैतन्यातिरिक्ता काचन वृत्तिः न तिष्ठति परन्तु या विवेक ख्याति ख्याति ज्ञानं भवति ज्ञान सहभागिनी विद्यते ज्ञानेन सह विद्यमानत्वात् वास्तविक स्वरूप प्रतिष्ठापने सांख्य पद्धति न समर्था भवति अतः योगस्य अंशभूतमेव सांख्यादि शास्त्रं वास्तविकं शास्त्रं योग शास्त्रमेव इत्यादि निर्विघ्न ग्रंथ समाप्तये ये टाइप वाला था नहीं कभी जल्दी तो माही अक्षर भाई कितना ही नया वाला है ना इससे होगा इदानीं एक मंगल श्लोक
क्वचन पुस्तकेषु दृश्यते क्वचन न वदन्ति प्रत्येक यतो हि मिश्रेण सर्वमंगल श्लोक विषय कापि विवेचना न कृता यह माध्यम इत्यादि। परंतु विज्ञान भिक्षु व्याख्याने तस्य विवेचना दृश्यते। अतः वस्तुतः अधिकतराः विद्वांसः तस्य प्रक्षिप्तत्वम् अभ्युपगच्छन्ति। यतो हि विवेचनाद्वयोः मध्ये प्रामाण्यं तु मिश्राणाम् तत् प्रतिपादिता व्यवस्था वास्तविकी योगता। यदि तद व्याख्यानतः अस्मिन् व्याख्याने यदि मतभेदः दृश्यते चेत् तर्हि प्राशस्त्यं मिश्र व्याख्यानस्य। अतएव बहुभिः एवं प्रतिपादितं ये समंग अथ च सूत्रभाष्यादौ उत्तरापि मंगल श्लोकानाम् अवलोकनं न क्रियते। अत्रापि भाष्ये मंगल श्लोकः न विद्यते इत्येव अभ्युपगच्छन्ति। परंतु येषां मते मंगल श्लोकः विद्यते अतएव अत्र विज्ञान भिक्षुणा मंगल श्लोकस्य व्याख्या। निर्विघ्न ग्रंथ समाप्तये योग प्रवर्तकम् अनंतम् ईश्वरं स्मरन् शिष्याणां शास्त्रग्रहणानुष्ठानादौ अप्रतिबंधं तथैव प्रार्थयते। ग्रंथस्य आदौ मध्ये वा शिष्टाः जनाः मे ग्रंथः निर्विघ्नं यथा स्यात् तथा परिसमाप्यताम् इति कामनया शिष्टाः मंगलमाचरन्। अस्मिन्नपि अस्य ग्रंथे अस्य ग्रंथस्य निर्विघ्न परिसमाप्तये योग प्रवर्तकम् अनंतरम् ईश्वरं स्मरन्। मंगलाचरणं तावत् तदेकानन्त्येव आशीर्नमस्क्रिया वस्तु निर्देशात्मकं मंगलं भवति। एतच्च मंगलम् ईश्वरस्य यत् स्मरणं क्रियते नमनं क्रियते तन्नमस्कारात्मकम् एतन्मंगलं शिष्याणां शास्त्रग्रहणात् यही भगवान पतंजलि प्राप्त ग्रंथस्य निर्विघ्न परिसमाप्ते कृतं मंगलम न निर्विघ्न पर्यंत समाप्त है ना। योग प्रवर्तकम अनंतरम ईश्वरं स्मर तो स्मरणात्मकम यन मंगलम क्रियते तदपि मन्ये यत् मंगलम तावत् नमस्कारात्मकमे यतो हि वस्तु निर्देशः नास्ति। आशीर्वादात्मक अविद्या नास्ति। ओके मंगल श्लोक का व्याख्याता प्रोफेसर मिश्रा। मैंने रक्षण क्रियता दिया तो आशीर्वादात्मक विनम मंगल इसमें है। मंगल श्लोक यस्त्या रूपमाद्यम भगवतः तत्र सर्वत्र दृश्यते प्रथमोऽनंत रूपश्च द्वितीयो लक्ष्मणस्तथा तृतीयो बलरामश्च कलौ रामानुजो मुनि इत्यादि आगमेषु भगवतः पतंजलेः स्वरूपत्वं वर्णितमस्ति। अतः आद्यं प्रथमं शेषात्मकं सद्गुणात्मकम् एकम् आद्यं स्वरूपं त्यक्त्वा
प्रभवति जगतो नेकधा अनुग्रह भिन्न भिन्न प्रकारेण भिन्न भिन्न विधिना सर्वेषां जनानां उपकाराय दक्षिण क्लेल राशि विषम विषधरो नेकवक्त्रस्तु भोगी। दक्षिण क्लेश राशि जिसमें विनष्ट हो गई है, विनष्टा क्लेश राशय यस्मिन् क्लेशस्य लेशमात्रमपि यत्र नास्ति एवं भूत विषम विषधर अति कठिनतम यह विष विषमो यह विष कम विषम माने अति उग्रम विषम विषय उग्रता स्थापनीय विषम विषधर अनेक वक्त्रस्तु भोगी अनेक फलशाली अतएव सुभोगी सर्पाकार सर्वज्ञान प्रसूति अथ च समस्तानां ज्ञानानां उत्पत्ति स्थान परिकर पीतये यस्य नित्यम अथ च भुजग परिकर भुजगा परिवार स्वरूपा सर्पादय जस्य परिकरा सेवका सन्ति सहिता प्रीतये यस्य नित्यम सह अहिंसा देवा अभ्यास रक्षका विमल तनु योगो युक्त युक्ता योगस्य प्रदायकः योग शास्त्रस्य उपदेशकः अतः स्वयमपि योगी योग युक्ता योगः स्वयमपि योग विषये निष्णातः सन् अन्येषामपि योग शिक्षा प्रदा अभ्यास रक्षता अहिंसा अहिंसा अधिपति शेषस्वरूपः भगवान पतंजलि रक्षता पतंजलि अत्र नास्ति अहिंसा शेषावतारस्य अवतारत्वेन शेष पतंजल्योः अभेद बुद्धिया मंगलाचरणं कृतमस्ति एवं भूता तो इस श्लोकोत्तरे विचार्यते इदानीम् अत्र अनंतम ईश्वरं सुरं पतंजले तावत् पुनः तावत् पुनः शेषावतारस्य स्मरण अहिंसपदेन पतंजले महर्षि विशेषस्य उल्लेखः कर्तुं तु सम्यक् अहिंसा यतो हि अहिंसस्य अवतारभूतः पतंजलि अतः पतंजलिरपि नमनं संजातं स्तुति संजाता स्तुति सुवास्तविकः एतेन श्लोकेन अहिंसपदवाच्यता तु शेषनादि अतः सः शेषः परन्तु योगी योगः योगत्वे योगित्वे तस्य वर्णनं न शेषनादि अतः एवं कल्पयितुं शक्यते शेषावतारभूतस्य भूत पतंजलि अभ्या यतो हि सः योगी अतएव योगता योगस्य प्रवर्तकः अभ्या रक्षता यह तत्व यह स्वस्य आद्यं शेषाख्यं स्वरूपं त्यक्त्वा स्वांशैः ततो विभक्तो भूत्वा स्वस्वरूपेण अंशभूतेन विभक्तो भूत्वा लोकानुग्रहार्थं बलरामात् अवतारभूताः ये अवतारा भवन्ति ते अंशभूताः अंशी तु जस्य अवतार यथा नारायणस्य विष्णोः अवतारभूताः रामादया अंशभूताः भवन्ति तथैव अथावपि शेषः बलरामादिरूपेण आयुर्भवति सः शेषः वह युष्मान् शिष्यान् पालयेत् शास्त्रार्थग्रहणादि प्रतिबंधं निवारयतु विघ्न निवारणार्थं कृतमासीत् मंगलाचरणस्य प्रयोजनं तो शिष्यान् यत् शास्त्र विषयकं ज्ञानं तत् प्रतिबंधक निवृत्तये कारणं भवति प्रतिबंधकान् विघ्नान् निवारयतु वारयतु शेषं तत् अत्र च प्रमाणस्वरूपेण सर्वत्र तावतीयमृते ज्ञानान्न मुक्ति तत्त्वज्ञानात् मुक्ति इति तु वेदान्तशास्त्रस्यापि अथ च तत्त्वज्ञानात् सांख्यशास्त्रस्यापि अथ च न्यायशास्त्रेऽपि तत्त्वज्ञानान् निःश्रेयसाधिगमः
तो सर्वत्र तत्त्वज्ञानान् मुक्ति अत्र योगान् मुक्ति निश्चय प्राप्ति जितु काचन नवीना चर्चा अत्र दृश्यते अन्य शास्त्रैस्तः। अतः तत्र प्रमाण रूपेण कानिचित् वाक्यानि अत्र प्रदर्शयति। अध्यात्मयोग योगाधिगमेन मत्वा देवं धीरः हर्षशोकौजा धीरः पुरुषः योगशीलः पुरुषः अध्यात्म योगाधिगमेन लब्धात्म योगेन प्राप्तः अध्यात्म योगः येन सः अध्यात्म योग पुरुषः स पुरुषः अध्यात्म योग प्राप्य उपलब्ध्या देवं ज्ञात्वा देवस्वरूपं देवं स्वपुरुषस्वरूपं मतवा हर्षशोकौ जहाति। योग बलेन त्वम् अहम प्रकृतितः बुद्धितः भिन्नः बुद्धिगताः ये परिणामाः ये वा चित्तस्य बुद्धेः वृत्तयः ताः सर्वा अपि वृत्तयः मयि न सन्ति। तास्तु वृत्तयः बुद्धिधर्माः बुद्धौ विद्यमानाः पुरुषे कथम् तावत्काल पर्यन्तं तु वयम् अनुभवामः स्मरामः जानीमः अहमेव दुःखी अहं जाने अहं सुखी इत्यादयः प्रतीतयः सर्वेषु जायन्ते। लब्धनिश्चयः अरे मया सम्यक् ज्ञातम् अहम् इदानीं सुखी संवृत्तः इदानीं दुःखेन युक्तः तो समस्तानां सुख दुःखानां स्वात्मनि अनुभवः सर्वेषां जनानां लौकिकाः ज्ञानिनो वा भवन्तु अज्ञानिनो वा भवन्तु जायते। परन्तु यदि अध्यात्मयोगबलेन बुद्ध्यतिरिक्तत्वम् आत्मनि ज्ञायते आत्मस्वरूपं च बुद्धितत्वात् अतिरिक्तं बुद्धितत्वस्य धर्माः ज्ञान सुखित्व दुःखित्वादयः आत्मनि तेन तिष्ठन्ति। यदि एवं भूतं स्वरूपं ज्ञात्वा हर्षोऽपि जहाति शोकोऽपि जहाति तस्य कश्चन प्रासादो न भवति काचन पीडा न भवति। इति मयि कथम् अहं तु आदि वृत्तिर्निवृत्तोऽस्मि मयि एतेन सन्ति अन्यस्य सुखं दुःखं दृष्ट्वा कश्चन अन्यः नानुभवति। यस्य भवति सुखं दुःखं यस्मिन् तस्यैव अनुभवः तस्यैव च तद्विषयकं स्मरणादिकं जायते। यत्र जस्तु एतेषां सुखादीनाम् आधार एव नास्ति तो तस्मिन् पुरुषे एतेषाम् अनुभूति कथं स्यात्। अतः यदि देवस्य वास्तविकस्य पुरुषस्य स्वरूपं गृहीतं चेत् तस्य पुरुषस्य हर्षोऽपि न जायते शोकोऽपि न जायते। एवं यतो निर्विषयस्यास्य मनसः मुक्तिरिष्यते यतो निर्विषयं नित्यं मनः कार्यं मुमुक्षुणा। मनसोऽपि नित्यत्वम् आत्मनोऽपि नित्यत्वम् परन्तु मनो बुद्ध्यहंकाराणाम् अंतःकरणत्वेन तेषां या वृत्ति तया वृत्त्या सा वृत्ति यदि पुरुषे आगच्छति पुरुष विषय तदा पुरुषाकारा जाए ग्रहित का। यदि ग्रहणे सा वृत्ति ग्रहणे ज्ञान तदा ज्ञानाकारा सा वृत्तिर्जायते। यदि विषये घटादि विषयेषु अंतःकरणस्य वृत्तिर्जायते तदा घट विषयिणी घटाकारा वृत्तिरुच्यते। तो वृत्ति ग्रहित ग्रहण ग्राह्याकारा जायते।
एतासां वृत्तिना उत्पत्तिर्वा भवेत् परिणामो वा भवेत् निरोधो वा मनसस्तु नित्यता, जिसमें शास्त्रे उल्लेखे नित्यम मन मनस्तिष्ठत् आत्मा तिष्ठत्, परंतु यदि मनसा व्यापार भूता वृत्तिर्न प्रचलति तदानीं तु सुख दुखादि रहित एव प्रतिभाति, तदानीं वृत्ति निबंधन सुख दुखादिकं तत्र न जायते इति अस्य आशय। यतो निर्विषयस्य, निर्विषयस्य माने वृत्ति सहितस्य मनसा, मनसः संकल्पो वृत्ति इत्यत्र प्रतिपादितं। तो यत्र मनसि संकल्प विकल्पात्मिका वृत्तिर्न जायते निर्विषयस्य अस्य मनसः मुक्ति इष्यते। मनसः व्यापाराणि यदि प्रचलन्ति तदा सांसारिक कार्यस्य परिणामात्मकस्य प्रचलनं भवति। यदा तु मनसः निर्विषयत्वं सम्पन्न तदानीं तु न हि कश्चन लौकिकः व्यवहारः कर्तुं शक्यते, यतो निर्विषयं नित्यं मनः कार्यमुक्षुणा। वदन्त्यपि जनाः मनसः निवर्तनं यदि क्रियते विषयेषु, विषयेषु धावति मनः, मनः क्रियाशील, यदि मनसः परा विषयस्य पराङ्मुखः क्रियते तदानीं सः मुक्तो भवति। यदि वृत्तिरहितं मनः संजात काचन वृत्तिरेव मनसो नास्ति तदानीं का कथा सांसारिक व्यवहारस्य सांसारिक कार्याणां कथावशेषं भविष्यति। तावदेव निरोद्धव्यं यावत् धृतिगतं क्षयम् एतज्ज्ञानं च ध्यानं च शेषोऽन्यो ग्रन्थविस्तरः। तावदेव निरोद्धव्यं, समाधिना निरोधः कर्तव्यः यावत् धृति एतासां वृत्तीनां क्षयः न संजातः। एतज्ज्ञानं तावदेव निरोद्धव्यं यावत् धृतिगतं क्षयम् एतज्ज्ञानं च ध्यानं च शेषः। एतदेव ज्ञानम् एतदेव ध्यानं वृत्तीनाम् उपसंहारः क्षयः। शेषोऽन्यो ग्रन्थविस्तरः। अन्यासु चर्चा अतिरिक्ता एतासां वृत्तीनां निरोधः यथा स्यात् तथैव कर्तव्यः। तासां वृत्तीनां निरोधस्तु योगबलेनैव कर्तुं शक्यते। मुक्तिर्योगात् तथा योगः सम्यक् ज्ञानान्वहीयते तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः। मुक्तिर योगा, योगा मुक्तौ साधन, योग बलेन मुक्ति अथ च योग सम्यक् ज्ञान, सम्यक् ज्ञायते अनेन। सम्यक् ज्ञानम् असम्यक् ज्ञानमिति भेदेन त्रिविधं ज्ञानं कर्तव्यं। यद्वस्तु यादृशं वस्तु यादृशं विद्यते तद्रूपेणैव तज्ज्ञानं सम्यक् ज्ञानम्। वस्तु भिन्न स्वरूपात्मक ज्ञानस्य भिन्न स्वरूपेण जातम् तत्तु असम्यक् ज्ञानम्। यथा पीतः शङ्खः, शङ्खः पाण्डुरेव भवति, परन्तु काचकामलादिदोषदूषितेन नयनेन पीतत्वग्रहणे जाते शङ्खः पीतः इति ज्ञानं जायते। पीतत्वं तत्र नास्ति, तत्र पीतत्वग्रहो जातः। एतत् ज्ञानम् असम्यक् ज्ञानम्। परन्तु पीतं यदि पीतत्वेन ज्ञातं भवेत् तर्हि तु सम्यक् ज्ञानम्। इयमेव दशा अत्र बुद्धितत्वम् अचेतन अथ च कर्तृत्व संपन्नं बुद्धितत्व। परन्तु जब तत्र यदि चैतन्यं भासेत, चेतने पुरुषे अकर्तव्य यदि कर्तृत्वं भासेत तदा तु असम्यक् ज्ञानम्। यदि वस्तुतः पुरुषस्य यद् वास्तविकं चेतन स्वरूपम् अकर्तृत्वं च
तदेव यदि भासेत बुद्धौ कर्तृत्वमस्ति परंतु चैतन्य नास्ति। यदि एवं प्रतिभासेत तदा सम्यक् ज्ञानं भविष्यति। सम्यक् ज्ञानाच्च बुद्धेः अतिरिक्तं स्वरूपं ज्ञातं स्यात्, पुरुषस्य अतिरिक्तं स्वरूपं ज्ञानं स्यात्, तदा विवेकख्याति स्यात्। विवेकख्यात्यनन्तरम् अयं पुरुषः पुरुषस्य स्वरूपं जानाति। एवं सम्यक् ज्ञानात् योगः संजायते। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः। असौ योगी तपस्विभ्यः अधिकः अथ च ज्ञानिभ्योऽपि अधिकः मतः इत्येवं वेदेषु पुराणेषु च स्मृत्यादिषु च श्रूयते। अतः एवं वक्तुं न शक्यते ऋते ज्ञानान्न मुक्ति तत्त्वज्ञानादेव मुक्ति। न्याय दर्शने वेदांत दर्शनादिषु यत् तत्त्वज्ञानान् मुक्ति प्रतिपादनं विद्यते योगात् न मुक्ति इति न वक्तुं शक्यते। योगादपि मुक्ति सम्यक् ज्ञान योगात् मुक्तिः तर्हि सम्यक् ज्ञानात् मुक्तिः। सम्यक् ज्ञानात् तत्र तत्त्वज्ञानान् मुक्तिर्या प्रतिपादिता अस्ति तत्र तत्त्वज्ञानस्य मुक्तौ साक्षात्कारणता प्रतिपादिता। साक्षात्कारणता अत्र नास्ति। सम्यक् ज्ञानानन्तरम् एते मुक्तिस्वरूपं नावगच्छन्ति। एतेषां मते यदि पुरुषेण साकं ज्ञानात्मिका काचन वृत्तिः स्यात् तदा स न मुक्तः। बाह्याकार वृत्तीनां निरोधे जातेऽपि यदि यस्य विषयस्य ध्येयतां एते स्वीकुर्वन्ति तदा कारापि यदि वृत्तिस्तिष्ठति ज्ञानात्मकं ज्ञानमपि यदि किंचित् तिष्ठति तदा न वास्तविक मोक्ष स्वरूप। अतः तत्वज्ञानस्य साक्षात् तत्वज्ञानस्य प्रयोजकता तत्वज्ञाने बुद्धितत्वेपि प्रयोजकता प्रकृति तत्वेपि प्रयोजकता। एतेषां तत्त्वानाम् अवस्थितिरेव यदि न स्यात् तदा तेषां ज्ञानात् योगाधारि। ज्ञानं तु कमपि आश्रयमवलम्ब्य भविष्यति। अतः सर्वेषाम् उपयोगिता परन्तु प्रयोजकता रूपा। जनकता या भवति जनकता शब्देन इदानीम् उच्यते साक्षात् साक्षात् ज्ञानात् न अपितु योगादेव मुक्तिः एते स्वीकुर्वन्ति। एतेषां मते पुरुषस्वरूप परिज्ञानं न मुक्ति। सांख्यानां मते विद्यते पुरुषस्वरूप परिज्ञानं प्रकृतेः स्वरूप परिज्ञानं। प्रकृतिः अचेतना अथ च कर्त्री एतद्रूपेण प्रकृतितत्त्वं ज्ञायेत। पुरुषतत्त्वं यदि चेतनत्वेन अकर्तृत्वेन ज्ञायेत तदा विवेकख्याति। विवेकख्यातौ सत्यां मुक्ति। परन्तु एतेषां मते स्वस्वरूप प्रतिष्ठानं न तु स्वस्वरूप परिज्ञान स्वस्वरूपे अवस्थिति। अतएव तु संप्रज्ञाता संप्राज्ञातयोर्भेदः। यतोहि संप्रज्ञात समाधीते वृत्तिरूपेण व्यवहरन्ति ज्ञानात्मकेन रूपेण न व्यवहरन्ति। यथा वेदान्तीनां मते ज्ञानस्वरूपता भवति नैयायिकानां मते ज्ञानध्वंसादयः पुरुषे जायन्ते तथैतन्मतं नास्ति। विज्ञानाकारा विवृत्तिरेव। तस्याः वृत्तेः अत्यन्तं यदा उच्छेदस्य समूलोच्छेदः तदैव असंप्रज्ञात समाधि। समूलोच्छेदः संप्रज्ञाते नास्ति। अतः पूर्ण समाधित्वं नास्ति तत्र अपि च समाध्यङ्गत्वं प्रतिपादितम्। तत्र सम्यक् ज्ञानात् योगः भवति योगात् मुक्तिः भवति। यत्र सम्यक् ज्ञानं किं ग्रहणीयं तस्मात् योगः भवति। योगार्थात् निर्विकल्पक समाधि निर्विकल्पक असंप्रज्ञात समाधि असंप्रज्ञात समाधित एव मुक्तिः भवति। तर्हि मुक्तेः कारणम् असंप्रज्ञात समाधिः भवति। असंप्रज्ञात समाधेः कारणं सम्यक् ज्ञानं भवति। एतत् सम्यक् ज्ञानं किं भवति? सम्यक् ज्ञानं किं? सम्यक् ज्ञानम् एतदेव भवति यत् विवेकख्यातिर्यदा उच्यते
विवेक प्रकृति पुरुषयो स्वरूप विषय सांख्याचार्याणाम एतेषां तु कश्चन भेदः नास्ति। अकर्तृत्वम् एतेपि पुरुषस्य अभ्युपगच्छन्ति, चेतनत्वम् अभ्युपगच्छन्ति, परन्तु यथा सांख्यमते बुद्धौ प्रतिबिंबितं चैतन्यं बुद्धि चैतन्ययोः अभेदत्वेन भासन्ते। बुद्धिरेव पुरुषः, पुरुषैव बुद्धि। बुद्धिगता ये धर्माः विद्यन्ते यथा दर्पणस्य ते प्रतिबिंबादिकं स्थापयन्ति, दर्पणे अस्ति मालिन्यं, तत्र पुरुषस्य प्रतिबिंबो जातः। तो दर्पणगताः ये मालिन्यादयो दोषा तेन दोषेण पुरुषः स्वस्मिन् मुखे तत्र मालिन्यम् अनुभवति। मालिन्यं तु दर्पणगत तदेव असम्यक् ज्ञानं। बुद्धिगताः ये धर्मा केचन दोषवशा वही विपर्यय मिथ्याज्ञानादिवशा तत्र तदगतं मालिन्यं स्वस्मिन् अनुभवति पुरुषः। एतत् सर्वं ज्ञानं प्रमाण विपर्यय विकल्प निद्रा स्मृतयः प्रतिपादयन्ति क्लेशमूलकाः वृत्तयः। आदि वृत्तिभिः स्वस्वरूपं परिज्ञातं न भवति, अपितु बुद्धि अहम चेतन करोमि इति प्रतीतिर्जायते। चेतनो हम करोमि, अहं त्वं पुरुषे कर्तृत्वं पुरुषे नास्ति, परन्तु कृतिमत्तायाः व्यवहारः लोके दृश्यते। ये स व्यवहार कथं जायते? सम्यक् बुद्धि पुरुषयो अभेद ज्ञानादेव तत्र जायते। ये अभेद ज्ञानं यदस्ति तत् असम्यक् ज्ञानं है ना। यही तत्त्वाकारावृत्ति कुत्रचित् विषयाकारेण में उत्तम, कुचित् विषयग्रहीत्राकारेण, क्वचित् ज्ञानाकारेण यः वृत्तयः भवन्ति। एतत् सर्वम् असम्यक् ज्ञानं। सम्यक् ज्ञानं च वास्तविक विवेक ज्ञानं न वदामि। विवेकख्यायते पुरुषस्य यद् वास्तविकं स्वरूपं विद्यते तत्प्रमाणेन परिज्ञाय प्रकृतेश्च बुद्धेश्च यत् स्वरूपं तज्ज्ञानं ततः योगो विजायते। योग बाधकानि व्याधिस्यानि संशयादीनि वदिष्यन्ति, तेषां निवृत्तिः कथं तज्ज्ञानं स्यात् एतत् सर्वं तु अग्रे स्वतः प्रतिपादयिष्यते एव। तदेव सम्यक् ज्ञानं। सम्यक् ज्ञानात् मोक्षो न जाता, योगात् जाता। मध्ये योगः समागतः। अन्येषां मते यत् तत्त्वज्ञानं तदेव तत्त्वं किं? तद्वति तत्प्रकारकं ज्ञानमेव तत्त्वं भवति। यत् यादृशं वस्तु विद्यते तादृशस्य स्वरूपत्वमेव तत्त्वज्ञानात् झटिति मुक्ति। परन्तु अत्र तु तत्त्वज्ञानं योगः जायते, अयोगात् मुक्तिर्भवति, एवं व्यवस्था अस्ति। अतः किंचित अतिरिक्तत्वं सांख्यमतेन चल आत्मनि आत्मन इति अध्यात्म इति तत्त्वे श्रीमद्भक्ति एवं अत्र प्रतिपादितमस्ति अवस्था विशेषेण पंचविधत्वम्। योगस्तावत् महोदयेनापि सदैव यदि उक्तवासी चित्ते चित्ते विक्षिप्ते मूढेऽपि समाधयः भवति सम्भवति। तत्रापि यथा सत्वोद्रेकः यदा जायते तो रजस्तमसि अभिभूयेते, येषाम् अभिभवं सम्पाद्य सत्वोद्रीज तत्र वृत्ति निरोधो जाता है। सात्विक वृत्ते सात्विक वृत्तिया राजस वृत्ते तामस वृत्ते कदाचित् तामस वृत्तिया सात्विक वृत्ते राक्षसादीनां निरोधो भवति। तद्वृत्ति निरोधत्वं तु तत्रापि अस्ति न। अतः बाह्य विषय वृत्तिनां निरोधे न योग। बाह्य वृत्तीनां निरोधस्तु
आस्वव्यवस्था विद्य अध्यात्म विषय पुरुष स्वरूप विषय पुरुष स्वरूपे या वृत्तय संजाता तेषाम योगेन देवम मतलब अन्यथा तु सर्वदैव सर्वथैव समाधि प्रतिदिनं सहर्निशं प्रचलति बहूनां वृत्तीनां निरोध प्रतिदिनं सुषुप्त्यवस्थायां जायते किं सर्वदा योगे अतः अध्यात्मपदम् उपास्तम् इति मन्ये। तो इत्यादि स्मृतिषु च योगा मोक्ष हेतुतया विहिता। तो योगस्य मोक्ष कारणत्वं केवलं पतंजलिना नैव प्रतिपाद्यते एतत् पूर्वमपि स्मृत्यादिषु योगस्य मोक्ष हेतुत्वेन प्रतिपादनं दृश्यते। अतः आरम्भः नास्ति अत्र मोक्ष कारणताय कश्चन स्वतंत्र सिद्धान्तः मदीय एव नास्ति अपितु एतत् पूर्वमपि स्मृत्यादिषु पुराणेषु अत्र उपलभ्यते। अच्छा मोक्ष इत्यादि तत्र योग किं स्वरूपः किमुपायः केन वा द्वारेण ज्ञानमोक्षयोः कारणम् इत्यादिकं मुमुक्षूणां विविधिषुतं तत्र विषये योगः विचारणीयः। तत्र योग विषये किं स्वरूपः लक्षणं किम् अथ च योगस्य प्राप्तेः उपायः कः केन वा व्यापारेण केन वा साधनेन ज्ञान मोक्षयोः कार्यकारण भावः ज्ञान मोक्षयोः केन वा योगः केन प्रकारेण द्वारे तेन प्रकारेण ज्ञान मोक्षयोः उभयं प्रति अस्य कारणत्वं कथम् एतादृशी जिज्ञासा जायते। योग स्वरूप विषयिणी योगोपाय विषयिणी अथवा योगस्य कथं ज्ञान मोक्षयोः कारणं योगा भवति इत्यादिकं मुमुक्षूणां मोक्षेच्छूणां जनानां जिज्ञासितं भवति। ब्रह्ममीमांसा सांख्यादिषु च ज्ञानमेव विचारितं बाहुल्येन ज्ञान साधनमात्रस्तु योगः संक्षेपतः। बाहुल्येन ब्रह्म विषयक शास्त्रं वेदांत शास्त्रे अथ च मीमांसा शास्त्रे अथ च सांख्यादिषु च तत्त्वानां ज्ञानं पंचविंशति तत्त्वानां ब्रह्म तत्त्वस्य वा जीव तत्त्वस्य वा ज्ञानमेव विचारित बाहुल्ये अथ च ज्ञान साधन मात्रस्तु योगः तत्र सिद्धान्तेषु योगी ज्ञान साधनत्वं प्रतिपादितं मोक्ष कारणत्वं योगस्य न प्रतिपादितं तेषु शास्त्रेषु संक्षेपतः कुत्रचित् यत्र कुत्रचित् ज्ञान साधनता योगे प्रतिपादिता परंतु मोक्ष साधनता तो योगे न प्रतिपादिता। योगे संक्षेप ज्ञान जन्य योगस्तु संक्षेपतोपि तेषु मोक्षः अतः अति विस्तरेण द्विविधं योगम ज्ञान साधनीभूतस्य योगस्य निरूपणं तु तेषु शास्त्रेषु संक्षेपतः यत्र कुत्रचित् दृश्यते परंतु ज्ञानजन्यो योगः मोक्ष साधन इति तु कुत्रापि न विचारितमस्ति लोकनोक्ता। अतः अतिविस्तरेण द्विविधं योगं प्रतिपादयिषुः भगवान पतंजलि शिक्षावधानाय आदौ योगानुशासनं शास्त्रम् आरभ्यते प्रतिज्ञात्वा योगानुशासनम् इदानीम् आरभ्यते इति अथ योगानुशासनम् इति सूत्रेण योगशास्त्र निर्वचनस्य प्रतिज्ञा विहिता महर्षिणा पतंजलि। अथ योगानुशासनम् तदिदं सूत्रमाद्य समग्रं शास्त्रं सर्वलोकहिताय भगवान् बादरायणः व्यासस्य समग्रं शास्त्रम् आरभ्य एतत् प्रयोजनं सर्वलोकहितशास्त्रम्। किमर्थं योगशास्त्रप्रयणं समस्तानां लोकानाम् अनुग्रहार्थं कल्याणाय व्यासस्य अथेयमिति अधिकारार्थः
प्रथयादिने ये जात अधिकारार्थकत्वम् अधिकारस्य आरम्भणार्थकम् अतः अत्र यद्यपि गतदिवसे विचारितमासीत् आनन्तर्यम् अपशब्दार्थः ब्रह्मसूत्रे अथ च मीमांसासूत्रेषु सर्वत्र आनन्तर्यार्थकत्वम् अस्ति। अत्र कथं न आनन्तर्यार्थकत्वम्? अतः पूर्वं कश्चन अपेक्षितस्य विषयस्य योगानुशासन प्रदर्शनात् पूर्वं सामग्री रूपेण किंचित अपेक्षितं नासीत्। वेदांत शास्त्र परिज्ञानार्थं वेदार्थ विचाराय वेदानाम् अध्ययनम् आवश्यकमासीत्। धर्म विचारणायापि वेदाध्ययनम् आवश्यकमासीत्। समदम उपरितितिक्षादयः तत्र वेदान्ताध्ययने अपेक्षिता आसन्। अतः तत्र आनन्तर्यार्थकत्वं सार्थकम्। अत्र तु एतत् पूर्वम् एतत् शास्त्र विषये काचन चर्चा नासीत्, आरम्भः क्रियते। अतः आरम्भार्थकत्वमेव इत्यत्र प्रसिद्धं। तत्र उक्तमासीत् आरम्भार्थकत्वं स्वातन्त्र्येण भवता प्रयुक्तं, मंगलार्थकत्वं तु दृश्यते, आनन्तर्यार्थकत्वं तु दृष्टं, परन्तु आरम्भार्थकत्वं कुत्र अस्ति? तथैवं ज्योतिः इत्यादौ यज्ञादि प्रकरणे तत्र अथ शब्दस्य आरम्भकार्थकत्वं प्रसिद्धमस्ति। अतएव अत्रापि अथ शब्दस्य आरम्भ एव अर्थः इति तु वित्पादितं शास्त्रस्य। अथेयमिति अधिकारार्थ इत्यादि अधिकार शब्दः योगरूढतया आरम्भ एव मुख्यः। योगरूढं पदस्य चातुर्विध्यं भवन्तः जानन्ति एव। रूढं, यौगिकं, योगरूढम् एवं योगरूढं माने यो हि अर्थः योगेन बुध्यते स एव अर्थः यदि रूढ्यापि बुध्येत। योगरूढं यौगिकरूढं द्विविधं भवति। योगरूढं यौगिकरूढं द्विविधं भवति। योगरूढं तु यो हि अर्थः रूढ्या प्रतीयते स एव अर्थः यदि योगेनापि लभ्येते। यथा पंकजपदं पंकाज्जायते पंकजनिकर्तृत्व रूपः अर्थः योगेनापि अवयव व्युत्पत्त्यापि अथ च रूढ्या समुदाय शक्त्यापि स एव अर्थः बोध्यते। तो ये शब्दाः समुदायेनापि तमेव अर्थं प्रतिपादयन्ति, यम् अर्थम् अवयव शक्त्या प्रतिपादयन्ति। तत्पदं योगरूढसंज्ञया वर्ण्यन्ते। अत्रापि अधिकार शब्दः अधिक्रियते इति अधिकारः यदि व्युत्पत्त्या क्रियते अधिकारस्य आरम्भार्थकः समुदाय शक्त्यापि आरम्भकार्थकत्वमेव अथ च अवयव शक्त्यापि आरम्भार्थकत्वमेव विद्यते। अधिकार्यत्वम् एव मुख्य इति शास्त्रस्य अधिकार्यत्वं मुख्यमेव। यत्र च मुख्यार्थत्व माने लक्ष्यार्थ भिन्नत्व, लक्षणावृत्तिम अवलंब्य शक्त्या ही यो अर्थ प्रतिपाद्यते स एव अर्थः मुख्यार्थः। यत्र च अर्थस्य अधिकार्यत्वम् उच्यते यथा अथैवं ज्योतिरित्यादौ तत्र अधिकार्य शास्त्र विषयतया गौणं यत्र च अर्थस्य अधिकार्यत्वम् उच्यते अधिकार विषयत्वं प्रतिपाद्यते तत्र यथा अथैवं ज्योति अधिकार्य शास्त्र विषयत्वा अधिकार्यत्वस्य अर्थः अधिकार कार्यं यत् शास्त्रं तद विषयतया अर्थ अधिकार्यत्व रूपो यो हि अर्थः सा गौणः अर्थः। आरंभो ही योऽर्थः सह योगरूढ़ व्युत्पत्त्या वास्तविकः मुख्य अधिकार्यत्व रूप अर्थः न मुख्य गौणं तत् इत्यादि। एतेन शास्त्रस्य अनधिकार्यत्वम् अनिरूप्यत्वात् इत्यपास्तत्वम् अनधिकार्यत्वं शास्त्रे विद्यते अनिरूप्यत्वात् जत्र ज्ञान निरूप्यता जत्र विद्यते तत्रैव अधिकार्यता भवति।
निरूपणीयता जत्र विद्यते तत्र अधिकार्यता भवति, जत्र न निरूपणीयत्वं तत्र अधिकार्यत्वमपि न भवति। अतः अत्र अनधिकार्यत्वमेव निरूपणीयता नास्ति योगशास्त्रस्य, अतः अनधिकार्यत्वं स्यात्, अधिकार्यत्वं न स्यात्। तो इदानीम् उक्तम् अत्र अधिकार शब्दः मुख्य अर्थ आरम्भार्थक, निरूपणीयार्थकता नास्ति। अधिकार्यत्व रूपः अधिकार विषयत्वम्, अधिकार्य शास्त्र विषयत्व रूपो हि अर्थ, सः अर्थः गौणः, सः अर्थः निरूपणीये भवति। अत्र निरूपणीयत्वाभावेपि पूर्वम् अनिरूपित विषयता सानित्वेपि अत्र अधिकारत्वं सुषमेव, यतोहि अधिकारः सत्य आरंभार्थकः, तो आरंभस्तु क्रियते एव निरूपणीयता भी इत्येतन् मतं, क्योंकि गौणार्थं परित्यज्य यदि वास्तविकम् अर्थमादाय व्यवस्था संभवति चेत् तर्हि गौण अर्थ त्यज्यते। जत्र वास्तविक अर्थात् शक्यार्थमादाय बोध संपादयितुं न शक्यते तत्रैव गौणभूतानां लक्ष्यभूतानाम् अर्थः लक्ष्यभूतार्थः स्वीक्रियते। यथा गंगायां गंगापद भगीरथ रथखातावच्छिन्न जल प्रवाह रूप जल प्रवाहे आभीरपल्याः स्थापनं कर्तुं न शक्यते। अन्यानुपत्तिर्वा भवेत् तात्पर्यानुपत्ति तत्र लक्ष्यार्थः स्वीक्रियते। अत्र निरूपणीयता इदानीम् आरब्धा विद्यते, आरम्भः विद्यते। तो वास्तविक आरम्भस्य अथ शब्दार्थस्य स्वीकारे काचन अनुपपत्तेरभावः अत्र गौणार्थत्वं नाभिवेयेते, किंचित प्रयोजनम् नास्ति गौणस्य अर्थस्य स्वीकारे। चल एतेन शास्त्रस्थितिपास्तः प्रकृतभाष्य विरोधः, प्रकृतभाष्ये तावत् आरम्भः एव क्रियते, निरूपणीयार्थकता नास्ति। प्रश्नाद्यर्थकत्वम् अथ शब्दस्य किं कुत्रापि नास्ति। किं भो आरम्भ एव अर्थः, आरम्भातिरिक्तः कश्चन अर्थो नास्ति किम्? प्रश्नाद्यर्थकत्वं किम् अथ शब्दस्य कुत्रापि नास्ति इत्यतः अयम् अथ शब्दः, अयम् पदेन किम् अयम्, अयम् मूले विद्यते। हाँ अच्छा, तो अयमिति अधिकारार्थः अर्थात् अधिकारवाचक अयम् अथ शब्दः, अंगुल्या निर्दिश्यमानः अयमेव अथ शब्दः। सर्वत्र विद्यमाना अथ शब्दाः न हि अधिकारवाचकाः। एतद् ग्रन्थे, एतत् प्रकरणे, एतत् शास्त्रे यो हि अथ शब्दः समायातः स अधिकारवाचकः। नहि मया एवं प्रतिज्ञातम्, ये अथ शब्दाः सन्ति ते सर्वे अधिकारवाचकाः एव। तर्हि भिन्नार्थकत्व स्वीकारे वचनस्य विरोधः स्यात्। परन्तु अत्र स्थले उपस्थापितो यो हि अथ शब्दः विद्यते तत्तु अधिकारवाचकः। अतः तेन साकं न विरोधः। प्रश्नाद्यर्थकत्वम् आनन्तर्यार्थकत्वम् अथ शब्दस्य भवेत्। निकात्यामि अधिकारत्वाधिकारवाचक अथ शब्दस्य नास्ति इत्याशंका निराशा युक्तमेव। अधिकारार्थ अधिकार अयं शब्दस्य कथनेन पूर्ववर्ती विद्यमानस्यैव अथ शब्दस्य एतदर्थः स्वीक्रियते। सर्वेषाम् शब्दानां सामान्यतः अधिकारवाचकत्वं नाभिधीयते। अधिकारार्थ अधिकारवाचक अथ शब्दस्य च उच्चारणमात्रेण मंगलत्रमैबोध्यं शिष्टस्य शास्त्रं यथा उक्तं न, उदकुंभं जलपूरितं कुंभं दृष्ट्वा यात्रार्थं कश्चन गच्छति तत्र जलपरिपूर्णं कलशं दृष्ट्वा मंगलं जातम् इति अनुभवति। भगवद्भजनादिरूपं कीर्तनादिकं श्रवणं
यदि संजातम तत्रापि मंगलम स्वतः जायते। तो अथ शब्दोपि उच्चारण मात्रेण मंगलत्वभिभूत्य मंगलार्थकतायापि निराशा न क्रियते मंगलवाचकमपि भवतु। शिष्टस्य शासनम अनुशासनम तेन शास्त्रस्य गुरुमूलकतया सूत्रकारेण प्रामाण्यं दर्शितम्। यतो हि आधुनिक कश्चन वक्ता यदि कमपि अर्थं प्रतिपादयति चेत् तत्र संशयः स्यात्। एतेन यत् प्रतिपादितं किं समीचीनम् असमीचीनं वा प्रामाणिकम् अप्रामाणिकं वा इत्याकारक संदेहः जायते। यदि काचन शास्त्रसम्मता वाणी तेन प्रतिपादिता भवति और शास्त्रकाराणाम् अस्माकं परिज्ञानमस्ति शास्त्रेषु एवं वर्णितं भवति तदा तद्वचने स्वतः प्रामाण्यं लभ्यते। अतः यदि ग्रंथकर्त्रैव इदं प्रतिपादितं तत्र दोषवशात् प्रामाण्यम् आशंक्येत, परन्तु गुरुमूलकतया तस्य अनुशासनं यत् पूर्वं प्रतिपादितमासीत् तस्यैव शिष्टस्य माने पूर्वं प्रतिपादितस्य शास्त्रेषु इदानीम् अनुशासनं क्रियते। तेन शास्त्रस्य गुरुमूलकतया परंपरा लब्धतया सूत्रकारेण प्रामाण्यं प्रदर्शितम्। यथा हिरण्यगर्भो योगस्य वक्ता नाम्यः पुरातनः असौ योगः हिरण्यगर्भः अस्य वक्ता इत्येवं प्रतिपादने हिरण्यगर्भवचने महत्प्रामाण्यमस्ति। अतः तत्सिद्धान्तस्यैव अत्रापि प्रतिपादितत्वात् अत्र कश्चन प्रामाण्यशङ्का लेशोऽपि न जायते। योगी याज्ञवल्क्येन हिरण्यगर्भस्य आदिगुरुत्वबोधनम् आदिगुरु सर्वेषाम् आदिगुरु हिरण्यगर्भः इति महर्षिणा याज्ञवल्क्येन प्रतिपादितमस्ति। अतः तत्र प्रामाण्यस्य आशंका न कर्तुम् इदम् अप्रमापि स्यात् इत्येवं कल्पनापि तत्र न कर्तुं शक्यते। योगस्य अनुशासनं शास्त्रम् अधिकृतं वेदितव्यम् शिष्यैः इति शेषः। योग विषयकं शास्त्रम् इदानीम् आरभ्यते शिष्यैः एतद् ज्ञातव्यम् इति पूर्णेन सूत्रस्य शिष्यावधानम् शिष्यावधानार्थकत्वं सूचितं भवति। शान्तचित्ततया अवहित सावधानचित्तत्वेन शिष्याः एतत् शास्त्रं गृह्णन्तु जानन्तु। यतो हि शास्त्रमिदं सकलानर्थपरिहारकम् समस्तानां दुःखानां निवृत्तिपुरस्सरं नित्यसुखसम्पादकम्। अतः शिष्याः अपि ध्यानेन इमं शास्त्रं जानीयुः। सूचितं योगस्य च फलं सूत्रभाष्ययोः स्थाने स्थाने वक्ष्यमाणं मया उत्तरसूत्रावतारिकायामपि संक्षेपात् वक्ष्यते। सूत्रभाष्ययोः स्थाने स्थाने योगस्य किं फलं योगेन को लाभः प्रयोजनमनुद्दिश्य मंदोऽपि न प्रवर्तते। अथ योगस्य अनुशासनं तु क्रियते परन्तु काचन न्यूनता तत्फलं तु न प्रदर्शितं। फलज्ञानमन्तरा उपाये प्रवृत्ति कथं स्यात्। अतः इदानीं तां न्यूनतां परिहर्तु कामः वार्तिककारः वदति। सूत्रभाष्ययोः मध्ये स्थाने स्थाने तत्र तत्र संक्षेपात् योगेन को लाभः योगस्य फलं किम् इति वक्ष्यते। योगलक्षणपरतया द्वितीय सूत्रम् अवतारयिष्यति। तत्र युज समाधौ इति योगलक्षणस्य प्रसिद्धत्वात् लक्षणान्तराकाङ्क्षैव नास्ति इत्याशङ्कां तस्य अतिव्याप्तत्वेन उपाख्यात्। व्याख्यानस्य व्याख्यानयोर्मध्ये किञ्चित् वैचित्र्यं समागतं। पूर्वं कथितमासीत् युजुर्योगे इति शब्दादपि योगशब्दस्य इति धातोरपि योगशब्दस्य उत्पत्तिर्भवति। एवं युजि समाधौ इत्यनेन प्रथमधातुतः ज्ञातस्य योगशब्दस्य संयोगार्थकत्वं द्वितीय धातुतः योगार्थकत्वं चित्तवृत्ति निरोधार्थकत्वं तर्हि कः वास्तविकः अर्थः है ना।
अतः योग समाधि इति पूर्वम शब्द संदेहा अर्थे भी संदेह इति तत्वैशार्थिकारेण प्रतिदानी उच्यते। युज समाधौ इति योग लक्षण से प्रसिद्धत्वा किंचित तत भाष्यवाक्यस्य प्रयोजनांतरम इति दर्शयन्ति। योग लक्षण से योग व्युत्पत्तिरेव लक्षण बहुषु स्थलेषु दृश्यते। यथा प्रमाण लक्षणं शास्त्रेषु न दृश्यते अपितु सर्वत्र प्रमाकरणत्वं प्रमाण लक्षणं भिन्नं भिन्नं भिन्न भिन्न सिद्धांतानुसारेण पश्यामः, परंतु सर्वत्र प्रमाण लक्षण प्रमाकरणं प्रमाणम् इति लभ्यते। अप्रमाकरणमेव व्युत्पत्ति प्रमीयते अनेन प्रमाकरण, तो व्युत्पत्तिरेव लक्षणं। तथैव योगस्य युज समाधौ इति योग लक्षणं तु धातुरेव लक्ष्यते। योगाभावार्थक भाव प्रत्यय से कश्चन अतिरिक्त अर्थ न भवति। युज धातोरेव अर्थ तो समाधिर योग धातु नैव, युज धातु नैव योगस्य लक्षणं लभ्यते। योगस्य लक्षणं अतिरिक्तं कथं करणीयं किमर्थम् इति शंका। युज समाधौ इति योग लक्षणस्य प्रसिद्धत्वात् लक्षणान्तराकांक्षैव नास्ति इत्याशंकां तस्य अतिव्याप्तत्वेन आदौ अपाकरोति। यदि समाधिर्योग समाधि स्यात् तर्हि समाधिस्तु चित्तवृत्ति निरोधः। तो चित्तवृत्तीनां निरोधस्तु मध्ये मध्ये सर्वास्वपि अवस्थासु भवति। यथा व्यवहार काले कदाचित् सत्वस्य अभिभवः सात्विक वृत्तीनामेव भवति, तामस वृत्तीनामेव भवति। अभिभव एव तो निरोधः। एतयोः सांख्ययोग मतयोर्विनाशस्तु भवत्येव न मन्ये। सर्वे पदार्थाः यथावत् तिष्ठन्ति, आकार भेदः जायते यत्र परिणाम संज्ञया वदन्ति। तर्हि प्रकृतिपि निरोध शब्देन परिणामभावः अर्थात स्वकारणे विलय। तो सात्विक वृत्तिना तत्वात्मके कारणीभूते तमसः उद्रेका विलय जायते। विलयेव तो वृत्ति निरोधा एतन्मते वृत्ति निरोधस्तु सर्वत्र विद्यते। तो सर्वदैव सर्वावस्थासु समाधि स्यात् यदि लक्षणं न क्रियेत सच। अतः तस्य अर्थः सच सार्वभौमश्चित्तस्य धर्मः इति युजि समाधौ इत्यनुशासनतः प्रसिद्धः योगः समाधि चित्तवृत्ति निरोध रूपः। सार्वभौम सर्वासु अवस्थासु मन्ये चित्तवृत्ति निरोधस्तु यदि सर्वत्र विद्यते लक्षणमपि योगश्चित्तवृत्ति निरोधः तदा योगेन का प्राप्ति किम योगस्य वैलक्षण्यं त्रैकालिकत्वं बद्धावस्थायां मुक्तावस्थायां सर्वदैव योग व्यवस्थिति। तर्हि तत् सार्वभौम सर्वासु भूमिषु भवः चित्तस्य धर्मः। तत्र निरोधे स्थैर्यं न भवति। चित्तावस्थायां वा भवेत्, मूढावस्थायां वा भवेत्, विक्षिप्तावस्थायां भवेत्, तत्र यो हि चित्तवृत्ति निरोधः भवति क्षणिकः किंचित कालिकः। किंचित काले वृत्ति निरोधः जायते, अपरस्मिन् काले पुनः वृत्तयः जायन्ते। अतः न तत्र व्यवहार सार्वभौमो सार्वकालिकोऽपि न भवति इत्येवं वक्तुं शक्यते। सर्वासु अवस्थासु सर्वस्मिन् काले निरोधः तत्र बद्धावस्थायां न जायते। किंचित काल पर्यन्तं निरोधो भवति, पुनः वृत्तीनाम् उत्कर्षः जायते। अतः न स समाधि वृत्ति निरोध स सार्वभौम
सर्वासु भक्षणासु चित्ताद्यवस्थासु साधारण चित्तस्य धर्म स्वाभाविक जलस्य द्रवत्ववत् जले यथा द्रवत्व स्वाभाविकं भवति किंचित कस्मिंश्चित् काले विद्युदादिवशा यदि द्रवत्व प्रतिरोधः जायते परंतु ऊष्मा विलीने जाते तत्र पुनरपि द्रवत्वं भवति। अतः स्वाभाविकं सांसिद्धिकं यथा द्रवत्वं भवति तथैव स्वाभाविक सर्वभूमि साधारण सर्वावस्थासु यो हि चित्तस्य धर्मः स एव समाधि। चित्ताद्यवस्थायामपि यत् किंचित् वृत्ति निरोधा अस्ति सुस्पष्टं वदति तथा च अलक्ष्यासु अवस्थासु तल्लक्षणमति व्याप्तं स्यात्। लक्ष्यभूताः अवस्थाः सन्ति एकाग्रावस्था अथ च निरोधावस्था। तत्र तु यदि लक्षणं गच्छति चेत् तत्तु साधु परन्तु चित्तमूढ विक्षिप्तावस्थायामपि यदि लक्षण चित्त वृत्ति निरोधात्मकं समाधिलक्षणं गच्छति चेत् तत्तु बाधकमेव अतिव्याप्तिग्रस्तम्। लक्ष्यत्वम् एकाग्रतायाः निरोधस्य अलक्ष्यत्वं चित्तावस्थायाः मूढावस्थायाः विक्षिप्तावस्था। तत्रापि चेत् यत् किञ्चित् वृत्ति निरोधे जाते यदि वृत्ति निरोधात्मकं लक्षणं तत्र गच्छति चेत् अति अलक्ष्यासु चित्ताद्यवस्थासु यदि लक्षणं समापतति चेत् अति व्याप्तमिति तास्ताः सर्वाः भूमय इत्याकांक्षा। तत्र भाष्ये उक्तं सार्वभौमश्चित्तस्य धर्मः तकास्ता भूमय इति आकांक्षा उदेति तत् आकांक्षोपशमनाय इदानीम् उच्यते चित्तमित्यादि। चित्तं रजसा विषयस्यैव वृत्तिमत् तस्यावस्थाया भेदः चित्तं मूढं विक्षिप्तं अथ च एकाग्रम् अनिरोधः पंचविधाः भूमयः प्रतिपादिताः सन्ति। वार्तिककारः इदानीं तेषां संक्षेपतः किञ्चित् स्वरूपं प्रतिपादयति। किं तावत् चित्तं रजसा विषयेष्वेव वृत्तिमत्। रजो गुणेन विषयेषु या यद वृत्तिमत् भवति वृत्तिमती या अवस्था भवति सा चित्तावस्था। रजगुण प्रधान तत्र सत्वस्य प्राधान्यं न भवति तमसो वा न प्राधान्यं तत्त्व तमसि अभिभूते स्तः अपितु रजसा या वृत्ति प्रचलिता भवति सा वृत्ति यस्याम् अवस्थायां भवति सा अवस्था चित्तावस्था। मूढ़ं तमसा निद्रादिवृत्तिमत् मूढ़ता एवं भवति कर्तव्य कर्तव्य विवेक शून्य एवं मूढ़ा भवति। अकर्तव्य प्रधान राजसा इति व्यवह्रियते और कर्तव्य प्रधान जनः सात्विकः इति। और कर्तव्य अकर्तव्य विवेक शून्य मूढ़ा मूर्खा इति यं जनाः बोधयन्ति सा एव वृत्ति सा कथं भवति। किमपि न जानाति इदानीं किं कर्तव्यं तदानीं किं इदानीं किं वक्तव्यम् इदानीं किमपि न करणीयं है न। एतत् सर्वज्ञानरहितानामेव मूढत्व व्यवहारः लोके दृश्यते। तो मूढमपि तथैव यथा निद्रावेलायां सुषुप्तिवेलायां कस्यापि विषयस्य भानं न भवति तथैव मूढस्य है न वास्तविकस्य अवास्तविकस्य वा ज्ञानस्य तत्र राहित्यमेव तिष्ठति। अतः तमसः अत्र उद्रेको भवति अतत्वरजसाम् अभिभवः जायते। अतः अस्या अवस्था तमसा निद्रादिवृत्तिमत् यद् भवति सा अवस्था मूढावस्था। चित्तात् किञ्चित् विशिष्टं विक्षिप्तं चित्तात् विशिष्टं विक्षिप्तम् इति व्युत्पत्त्या विक्षिप्तं तावत् सत्त्वाधिक्येन समादधत विचित्तं रजो मात्रया अंतरात्मदा विषयांतरवृत्तिमत् भवति। तत्र रज प्रधाना या वृत्तिः यत्र तादृश वृत्तिमत् यत् तत् चित्तावस्था चित्तावस्था तम प्रधान वृत्तिमत् या अवस्था सा
सत्व प्रधान वृत्तिमती या अवस्था विद्यते सा तु विक्षिप्त अवस्था तस्यामपि समाधानं किंचित भवति तत्र किंचित किंचित एकाग्रता भवति परंतु मध्ये मध्ये रजस्य लेशस्तिष्ठत्वे अभिभूता सन्ति न शुद्ध सत्व प्रधाना नास्ति सत्वस्य आधिक्यं रजस्य तमसस्य न्यूनता स्वल्पता विद्यते तया अंतरांतरा मध्ये मध्ये विषयांतर विषयेन यदपि वृत्तिर्जायते बाह्यवृत्तयोपि जायन्ते अतः तद विक्षिप्तावस्था विक्षिप्तम इति संज्ञया परिकीर्त्यते। तो रज प्रधान वृत्तिमत अवस्था क्षिप्तम है ना, तम प्रधान वृत्तिमत अवस्था सत्व प्रधान वृत्तिमत सत्व से प्राधान्य किंचित एकाग्रता वैकाग्र्यं किंचित किंचित जायते परंतु मध्ये रजसा विघ्नः संजायते मध्ये मध्ये बाह्यवृत्तीनामपि तत्र प्रसरो भवति अतः इयमपि अवस्था नहीं समाप्त्यवस्था न शक्यते। एकस्मिन्नेव विषये अयं शिखा यस्य चित्तदीपस्य इति एकाग्रं विशुद्ध सत्वतया एकस्मिन्नेव विषये वक्षमाणावधीकृत काल पर्यन्तम् अचंचलम निवातस्थ दीपवत् अथच एकस्मिन्नेव विषये यथा दीपः वायुना संचालितः इतस्ततः गच्छति कदाचित् इतः प्रकाशं करोति कदाचित् ततः प्रकाशं करोति यदि निवातस्थः दीपस्य तर्हि एकत्रैव तस्य शिखा ज्वाला प्रचरति एकाग्र रूपेण तेन प्रकाशेन किमपि कार्यं किमपि अवलोकनम् असमाधि कर्तुं शक्यते परंतु या दीपशिखा चलमाना विद्यते इतस्ततः गच्छति तेन तया दीपशिखया किमपि कार्यं संपादयितुं न शक्यते तमसि अंधकारः कदाचित् दीपशिखा इतः गच्छति ततः गच्छति कदाचित् प्रकाशः तत्र गतः कदाचित् तत्र गतः चाञ्चल्यं यदि अस्ति तदा तेन किमपि कार्यं निर्वर्तयितुं न शक्यते लेकिन यदि निर्वात दीपस्य वातः तत्र बाधकः स्वप्रकाशस्य बहिः प्रसारणे वातः बाधकः विद्यते अतेन बाधकेन रहितः यो हि निर्वात दीपः स्वकीयं प्रकाश्यं वस्तु सुष्ठु प्रतिपादयितुं समर्थो भवति एवमेव एकस्मिन्नेव विषये अयं शिखा यस्य चित्तदीपस्य एकस्मिन्नेव विषये अग्रं शिखा अयं शिखा अग्रम शिखा यस्य चित्तदीपस्य इति एकाग्रम एकाग्र की व्युत्पत्ति कह रहा है एक ही अग्रह एकम अगरम जस्य एकस्मिन् विषये अग्रम प्राधान्य अधीक्षणम अवलोकन विषय जस्य इति व्युत्पत्ति कर एकाग्र है नाम पड़ा हुआ है समाधिर नाम तो हाँ तो एक पद को रखा एकस्मिन् सप्तम्यंत किया एकस्मिन् विषय अग्रम शिखा प्राधान यस्य चित्तदीपस्य एकस्मिन् विषये अनुरक्तम संलग्नम एकस्मिन्नेव विषये यत्र वृत्ति समाहिता विद्यते यही ध्येयाकारा जो वृत्ति होती है बाह्य विषयाणां